देवा अगन्मामृता अभूम प्रजापते प्रजा अभूम वैट् स्वाहा। हरिः ॐ मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः जो महि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः। कयानशिरा भुवधूते सदा वृधः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्ठो मत्सदन्तसः दृढाचिदारुजे वसु अभिकुणः सखीनामविता चरित्रीणां सतं भवास्यूतिभिः कया त्वन्न ऊत्या विप्रमन्दसे बृहन्न कया स्तोतिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रतदेवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुंरात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूखना वाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिश्रव